प्रधानमंत्री सीओपी षड्विंशति सम्मेलने भागग्रहीतुं ब्रिटेनस्य ग्लास्को नगरं प्राप्तवान्। तत्र सः सीओपी षड्विंशति सम्मेलने भागग्रहणं करिष्यति। अन्य नेतृभिः सह शून्योत्सर्जन सम्बद्ध विषयेषु चर्चा। त्रिंशत् सहस्राधिकाः प्रतिनिधीनां शताधिक देशेभ्यः सम्मेलने भागः। जी विंशति रोम घोषणापत्रम सम्मुखीभूतम्। सर्वेषां सदस्य देशानां वैश्विक तापमानं 1.5 डिग्री मितं न्यूनीकर्तुं सहमति। कार्बनोत्सर्जनस्य नियंत्रणार्थं सर्वेषां देशानां सहयोगे बलम्। सममेव घोषणापत्रे सूच्यौषधाय स्वीकृति। जी विंशति रोम घोषणापत्रे भारतस्य सतत विकासस्य मंत्राय समर्थनम्। प्रधानमन्त्रिणः मोदिनः दृष्टिकोणानुसारं सतत जीवनशैल्याः मन्त्रस्य विशिष्टता वर्तते। भारतं जी20 सम्मेलने सीमान्त कृषकाणां आजीविकां सुनियोजितुं प्रतिबद्धतां प्रकटितवान्। दिल्ली तमिलनाडु केरल राज्येषु अद्य प्रभृति प्रथमकक्षातः अष्टमीकक्षापर्यन्तं सर्वे विद्यालयाः उद्घाटयिष्यन्ते। आदेशानुसारं कक्षायां केवलं 50% छात्राः उपवेष्टुं शक्नुवन्ति। विशेष प्रबन्धाः च क्रियन्ते। अभिवादे, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री मोदी इटली देशे जी20 सम्मेलने भागं गृहीत्वा ब्रिटेनस्य ग्लास्को नगरं प्राप्तवान्। तत्र सः सीओपी षड्विंशति सम्मेलने भागं ग्रहणं करिष्यति। सीओपी षड्विंशति शिखर सम्मेलने 30,000+ प्रतिनिधयः शताधिक देशानां जलवायु कार्याचरणं वैश्विक संचेतनायां विचार विमर्शं च कर्तुं एकत्रिताः भवन्ति। देशानां आगामी दशकेषु शून्योत्सर्जन सम्बद्धानि लक्ष्य प्राप्तये प्रयासः भवेत्। सम्मेलने प्रधानमंत्री मोदी सहितं 20+ विभिन्न सर्वकाराणां प्रमुखाः राष्ट्रप्रमुखाः सम्मिलिताः भवन्ति। प्रधानमंत्री सम्मेलनात् अतिरिक्ततया ब्रिटेनस्य प्रधानमन्त्रिणा सह द्विपक्षीय वार्तामपि करिष्यति। वैश्विक सकल गृह्योत्पादस्य 80% सहभागितायाः देशानां संघटनस्य 16 शिखर सम्मेलनं रोमदेशे नूतन संकल्पैः निर्णयैः निश्चयैः च सह सम्पन्नः जातः। इंडोनेशिया देशस्य अध्यक्षतायां 17 शिखर सम्मेलनं बाली देशे 2022 वर्षे आयोजयिष्यते। सम्मेलने कोविड-19 संकटात् विमुञ्चयितुं सहयोग विवर्धने, अफगानिस्ताने मानवतायाः संकटं विलोक्य सहायतायै वित्तीय शोधन विवर्धने च इत्येतेषु विषयेषु सहमतिः अभवत्। विश्वस्य 60% जनसंख्या जी20 देशेषु निवसति। अस्मिन् क्रमे ग्लास्को नगरे यस्य COP26 सम्मेलनस्य आयोजनं भविष्यति, तस्मात् पूर्वं जी20 देशानां जलवायु परिवर्तनस्य विषये प्रतिबद्धता अत्यधिक महत्वपूर्णा वर्तते। जी20 देशानां प्रौद्योगिक्याः क्षेत्रे परस्परार्थिक सहयोगस्य दिशायां सहमतिः संजाता। अनेन जलवायु परिवर्तनस्य आह्वाननानि सतत विकासस्य गतिम् अवरोद्धुं न शक्नुवन्ति। भारतमस्यां दिशायां सम्मेलने सफलतां प्राप्तवत्। जी20 शिखर सम्मेलनं ह्यः समाप्तम् अभवत्। प्रधानमंत्री नरेन्द्र मोदी जी20 शिखर सम्मेलनस्य द्वितीय दिवसे विभिन्नेषु सत्रेषु भागम् अभजत्। अत्रावसरे प्रधानमंत्री मोदी जलवायु परिवर्तन पर्यावरण सतत विकास इत्येतेषु विषयेषु आयोजिते सत्रे भागं गृहीतवान् तथा च निज विचारान् प्रकटितवान्। इटली देशस्य प्रधानमंत्री मारिया दाग्री इत्येषः कार्बनोत्सर्जनस्य नियंत्रणार्थं सर्वेषां देशानां सहयोगे बलं दत्तवान्। तथ्यमिदं यत् अस्मिन् शिखर सम्मेलने ये देशाः भागम् अभजन् तेषां वैश्विक सकल गृह्योत्पादे सहभागः 80% अस्ति। अस्य वर्षस्य सम्मेलनस्य आयोजनं रोमनगरे अभवत्। इण्डोनेशियायाः अध्यक्षतायां 17 शिखर सम्मेलनस्य आयोजनम् अग्रिमे वर्षे बालिद्वीपे भविष्यति।
अस्य वर्षस्य सम्मेलने कोविड 19 इत्येतां महामारीं सम्मुखीकर्तुं परस्पर सहयोगवर्धने जलवायु परिवर्तन विषयेषु च देशानां सहमतिः संजाता। G20 countries committed to keeping the 1.5 target within reach with a series of immediate actions and medium-term commitments. We've decided to put coal behind us, starting with the international public commitment to eliminate finance for the new unabated coal, that all this finance will stop by 2021. Moreover, all G20 countries will commit to net zero emissions by mid-century. And we've moved much closer to the goal of reaching the $100 billion in climate finance to support vulnerable countries. प्रधानमंत्री नरेंद्र मोदी जी विंशति सम्मेलने इतर स्पेनस्य प्रधानमंत्रिणा पेड्रो सांचेजेन सह रोम देशे द्विपक्षीयोपवेशनं कृतवान्। उभयोर्देशयोः मध्ये संबंधान् दृढयितुं सार्थक चर्चा च अभवत्। उभौ देशौ व्यापार ऊर्जा नवाचार सहितं अन्य क्षेत्रेषु व्यापक सहयोगं कुर्वतः। रोमनगरे प्रधानमंत्री नरेंद्र मोदी जर्मन्याः राष्ट्राध्यक्षया एंजेला मर्केल इत्येतया सह मेलनम् अकरोत्। उभयोः नेत्रोः मध्ये विभिन्न विषयेषु चर्चा अभवत्। नेतृद्वयं भारत जर्मन्योः सम्बन्धानां विषये चर्चामपि कृतवत्। प्रधानमंत्री नरेंद्र मोदी इंडोनेशियायाः राष्ट्रपतिना जोको विडोडो इत्येतेन सह मेलनम् अकरोत्। उभयोः नेत्रोः मध्ये विभिन्न विषयेषु चर्चा अभवत्। नेतृद्वयं भारतस्य इंडोनेशियायोः आर्थिक सांस्कृतिक सम्बन्धानां विषये सुदृढीकरणार्थं बलं प्रदत्तवत्। G20 शिखर सम्मेलनस्य विषये केन्द्रीय मंत्री पीयूष गोयलः उक्तवान् यत् अस्मिन् सम्मेलने चर्चायाः मुख्य विषयौ ऊर्जा जलवायु परिवर्तनं च आस्ताम्। भारतं तथा च अन्य देशाः विकासशील देशानां पक्षे स्वमतं दत्तवन्तः। For the first time, we have also been able to put through that technologies today do not exist to be able to transition in a big way to clean energy, and innovation will play an important role in the years to come. The importance of energy security and the stability of energy markets has also been recognized at the G20 leaders summit. For the first time, the mention of the CDRI in accelerating the agenda of sustainable urban planning has been brought into the declaration. We are delighted. पीयूष गोयलः उक्तवान् यत् सम्मेलने कोरोना सूच्यौषधस्य आपत्कालिक प्रयोगार्थं विश्व स्वास्थ्य संघटनस्य प्रक्रियां कार्यपद्धतिं च सुदृढीकर्तुं चर्चा जाता। This communique gives a very strong message under the health section, where we have agreed that COVID-19 immunization is a global public good, and the recognition of COVID-19 vaccines, which are deemed to be safe and efficacious by the WHO, will be mutually accepted, subject of course to national law and privacy law that countries may have. But more importantly, it has been agreed that everybody will help to optimize the processes and procedures of the WTO for vaccine approval and emergency use authorization, and will also be strengthened. The WHO will be strengthened so that they can do recognition of vaccines faster. राजधान्यां दिल्ल्यां नूतन कोरोना प्रकरणेषु नैयून्यम् अभिलक्ष्य अद्य प्रभृति प्रथमकक्षातः अष्टमी कक्षापर्यन्तं सर्वे विद्यालयाः उद्घाटयिष्यन्ते। यद्यपि विद्यालयानाम् उद्घाटनानन्तरमपि दृश्यश्रव्य परान्तरजालीय माध्यमेन कक्षाः प्रचलिष्यन्ति। छात्राणाम् अभिभावकैः विद्यालयपक्षतः प्रेषिते गूगल फॉर्म इत्येतस्मिन् प्रपत्रे स्वसहमतिः प्रदातव्यम्। अवधेयमस्ति यत् विगत सप्ताहे दिल्ली आपदा प्रबंधन
प्राधिकरणेन नवेम्बर मासस्य प्रथमदिनांकतः सर्वेषां विद्यालयानां उद्घाटनस्य आदेशः प्रदत्तः आसीत्। आदेशानुसारं कक्षायाः केवलं 50% छात्राः उपवेष्टुं शक्नुवन्ति। तमिलनाडुराज्ये अपि अद्य प्रभृति प्रथमकक्षातः अष्टमीकक्षापर्यन्तं सर्वे विद्यालयाः उद्घाटयिष्यन्ते। कोरोना दिशानिर्देशानुसारं राज्यस्य राजकीय निजी विद्यालयाः उद्घाटयिष्यन्ते। अवधेयमस्ति यत् पूर्वमेव नवमीकक्षातः द्वादशकक्षापर्यन्तं सर्वे विद्यालयाः उद्घाटिताः। मुख्यमंत्री एम के स्टालिन इत्येतेन विद्यालयोद्घाटन विषये हर्षः प्रकटितः। सरदार वल्लभ भाई पटेल सभागारस्य उद्घाटनं कृतवान्। तेन सह केन्द्रीय पशुपालन मंत्री पुरुषोत्तम रूपाला अपि उपस्थितः आसीत्। अत्रावसरे अमित शाहः उक्तवान् यत् पूर्वं 200 लीटर मितं अमूल दुग्धं एकत्रितं भवति स्म, परं विगते वर्षे अमूलस्य व्यवसायः 53,000 कोटि रूप्यकाणां अभवत्। अगर छोटे लोगों की बड़ी संख्या एकजुट हो जाए और एक दिशा में चल पड़े तो बड़ी से बड़ी ताकत की निर्मिति हो सकती है। उसी को सहकारिता का कंसेप्ट कहते हैं, उसी को सहकारिता कहते हैं। और आज अमूल के आंदोलन ने एक कर दिखाया। आज 75वां वर्ष अमृत महोत्सव अमूल का चल रहा है और आप देखिए साहब, 200 लीटर के आसपास दूध एकत्रित होता था जब इसकी कल्पना की गई। आज यही अमूल का वार्षिक टर्नओवर 2020-21 के अंदर 53,000 करोड़ को क्रॉस कर चुका है। केंद्रीय गृह मंत्री सहकारिता मंत्री उक्तवान् यत् साम्प्रतं 36,00,000 अधिकाः कृषकाः अमूल समवायेन सह संलग्नाः सन्ति। अनेन कृषकाः लाभान्विताः भवन्ति। हर रोज 30 मिलियन दूध का प्रोसेसिंग और स्टोरेज ये करने की क्षमता आज अमूल ने विकसित की है। 36 लाख किसान परिवार इसको अपना व्यवसाय बनाकर इसके साथ जुड़े हुए हैं और अपना जीवन निर्वाह सम्मान के साथ कर रहे हैं। 18,600 से ज्यादा गांव की छोटी छोटी दुग्ध उत्पादक कोऑपरेटिव्स आज इस काम के अंदर व्यस्त है और अमूल को एक वटवृक्ष बनाने दे रही। रक्षा प्रमुख बिपिन रावत रविवासरे आकाशवाण्यां प्रसार भारती द्वारा आयोजितं सरदार पटेल स्मृति व्याख्यानं संबोधितवान्। रक्षा प्रमुखः भारतस्य एकीकरणे सरदार पटेलस्य भूमिकायाः विषये चर्चां कृतवान्। तेनोक्तं यत् देशस्य प्रथम गृहमन्त्री सरदार पटेलः भारतस्य एक राष्ट्ररूपे कल्पनां कृतवान्। भारतं तादृशः देशः अस्ति यत् स्वान्तरिकशक्तेः माध्यमेन आह्वानानि सम्मुखीकर्तुं शक्नोति। सरदार वल्लभ भाई पटेल वाज फॉन्डली रिमेम्बर्ड as the Iron Man of India. Sardar Patel had envisioned an Indian nation united in our diversity, resolute and determined to emerge as a power capable of rising to any challenge based on our internal strength. रक्षा प्रमुखेन बिपिन रावतेन उक्तं यत् सरदार पटेलः भारतस्य राजनैतिकीकरणम् अपि कृतवान्। It is to the credit of Sardar Patel that the integration of the princely Indian states into the Indian Union and the political unification of India took place. His contribution in integrating 565 princely states into a new independent India is unforgettable. Later, the liberation of Goa, Daman and Diu carried forward the consolidation of our territorial frontiers. Sardar Patel was also clearly conscious of the fact that independent India needed a steel frame to run its civil, military and administrative bureaucracy.
विंशति प्रतिविंशति विश्व क्रिकेट चषक स्पर्धायां न्यूजीलैंड दलेन भारतं पराजितम्। भारतस्य क्रीडकाः उत्कृष्ट भद्र प्रदर्शनं न कृतवन्तः। भारतस्य अग्रिम द्वन्द्वं नवंबर मासस्य तृतीय दिनांके अफगानिस्तानेन सह भविष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मंगलं भूयात्।